प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्ये च मुनीन् सर्वान् सर्वशास्त्रविशारदान्। श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदं कान्तारे पतिदुर्गे च सदा रक्षाकरां नृणाम्। श्रुत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बाह्यपिञ्चलसनौळिं शरश्चन्द्रनिबाननं राजीवलोचनं राजद्वेणुना भूषिताधरं दीर्घपिनमहाबाहुं श्रीवक्त्राङ्कितवक्षसं भूभारहरण्योद्यक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारादभिविरार्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवविभं भक्ता मन्त्रसर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा। ललाटं देवकीसुनः भ्रूयुग्मनन्दनन्दनः नयनौ पूतनाहन्त नासं शकटमर्दनः यमालार्जुनरुत्कर्णौ कपलौ नागमर्दनः दन्तान् गोपालकः पातु जीवं हय्यङ्गवीणाधृत् ओष्ठं धेनुकाजित्पयादधरं केशिनाशनः जिबुकं पातु गोविन्दो बलदेवानुजमुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहरिर्मे कौरौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरनाथो नाभिं द्वारावतीपतिः रुक्मिणीवल्लभः वृष्टजगनं शिशुपालः ऊरो पाण्डवदूतो मे जानुनि पार्थसारथिः विश्वरूपधरो जङ्गे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातो कृष्णकीलं वपुः दिवापाय जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदा तिभयान्मुक्तः कृष्णं भक्ति समाप्नुयात् इति श्रीकृष्णकवचम्। ವಿಡಿಯೋ ಇಷ್ಟ ಆದರೆ ಲೈಕ್ ಮಾಡಿ, ಶೇರ್ ಮಾಡಿ, ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ. ಧನ್ಯವಾದಗಳು.